శ్రీమాత్రే నమః. రుచికృత పితృస్తోత్రము. నమస్యేహం పితॄన్ భక్త్యా యే వసంత్యధిదేవతాః దేవైరపి హి తర్ప్యంతే యే శ్రాద్ధేషు స్వధోత్తరైః. నమస్యేహం పితॄన్ స్వర్గే యే తర్ప్యంతే మహర్షిభిः శ్రాద్ధైర్మనోమయైర్భక్త్యా భుక్తిముక్తిమభీప్సుభిः. నమస్యేహం పితॄన్ స్వర్గే సిద్ధాः సంతర్పయంతి యాన్ శ్రాద్ధేషు దివ్యైः సకలైరుపహారైరనుత్తమైः. నమస్యేహం పితॄన్ భక్త్యా యే అర్చ్యంతే గుహ్యకైర్దివి తన్మయత్వేన వాంఛద్భివృద్ధిర్యాత్యంతికీం పరాం. నమస్యేహం పితॄన్ మర్థైరచ్యంతే భువి యే సదా శ్రాద్ధేషు శ్రద్ధయాభీష్టలోకపుష్టిప్రదాయినః. నమస్యేహం పితॄన్ విప్రైరచ్యంతే భువి యే సదా వాంఛితాభీష్టలాభాయ ప్రాజాపత్యప్రదాయినః. నమస్యేహం పితॄన్ యే why తర్ప్యంతేరన్యవాసిభిः వంత్యైः శ్రాద్ధైర్యతాహారైస్తపో నిర్ధూతకల్మషైः. నమస్యేహం పితॄన్ విప్రైర్నైష్టికైర్ధర్మచారిభిः ये సంయతాత్మభిర్నిత్యం సంతర్ప్యంతే సమాధిభిः. నమస్యేహం పితॄన్ శ్రాద్ధైరాజన్యాన్స్తర్పయంతి యాన్ కవ్యైరశేషైర్విధివల్లోకద్వయఫలప్రదాన్. నమస్యేహం పితॄన్ వైశ్యైర్రచ్యంతే భువి యే సదా స్వకర్మాభిరతైర్నిత్యం పుష్పధూపాన్నవారిభిः. నమస్యేహం పితॄన్ శ్రాద్ధే శూద్రైరపి చ భక్తితः సంతర్ప్యంతే జగత్కృత్స్నం నామ్నా ఖ్యాతాः సుకాలినः. నమస్యేహం పితॄన్ శ్రాద్ధే పాతాళే యే మహాసురైः సంతర్ప్యంతే సుధాహారాస్త్యక్తతంభమదైः సదా. నమస్యేహం పితॄన్ శ్రాద్ధైరచ్యంతే యే రసాతలే భోగైరశేషైర్విధివన్నాగైः కామానభీప్సుభిः. నమస్యేహం పితॄన్ శ్రాద్ధైः సర్పైः సంతర్పితాన్ సదా తత్రైవ విధివన్మంత్రభోగసంపత్సమన్వితైः. పితॄనమస్యే నివసంతి సాక్షాద్యే దేవలోకే అథ మహీతలేవ తథాంతరిక్షే చ సురారిపూజ్యాస్తే మే ప్రతీచ్ఛంతు మనోపనీత్. పితॄనమస్యే పరమార్థభూతా ये वै విమానే నివసంత్యమూర్తాः యజంతి యానస్తమలైర్మనోభిర్యోగీశ్వరాः క్లేశవిముక్తిహేతూన్. పితॄనమస్యే దివి యే చ మూర్తాः స్వధాభుజः కామ్యఫలాభిసంధౌ ప్రదానసక్తాः సకలేప్సితానాం విముక్తిదాయేనభిసంహితేషు. తృప్యంతు తే అస్మిన్ పితరः సమస్తా ఇచ్ఛావతాం యే ప్రదిశంతి కాం సురత్వమింద్రత్వమితో అధికం వా గజాశ్వరత్నాని మహాగృహాని. సోమస్య యే రశ్మిషు యేర్కబింబే శుక్లే విమానే చ సదా వసంతి. తృప్యంతు తే అస్మిన్ పితరోన్నతో యై గంధానిదా పుష్టిమితో వ్రజంతు. येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुजन्ति विप्रशरीरसंस्थाः। ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः। ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्तैः सम्प्रीणितास्ते मुदमत्र यान्तु। कव्यान्यशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्पगन्धाम्बुजोज्येषु मया कृतेषु। दिने दिने ये प्रतिगृह्णातेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिम्। पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाः शूद्रजनस्य ये च। तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः। ये देव पूर्वाण्यभितृप्तिहेतो नश्नन्ति काव्यानि शुभाहृतानि तृप्ताच्च ये भूतिसृजो भवन्ति तृप्यन्तु ते अस्मिन् प्रणतोऽस्मि तेभ्यः। रक्षांसि भूतान्यसुरांस्तथोग्रा निर्नाशयन्तु त्वशिवं प्रजानाम्। आद्याः सुराणाममरेश पूज्या सृप्यन्तु ते अस्मिन् प्रणतोऽस्मि तेभ्यः। अग्निस्वाता बर्हिषद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया। अग्निस्वाताः पितृगणाः प्राचीं रक्षन्तु मे दिशं तथा बर्हिषदः पान्तु यां यां मे पितरः सदा। प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः। सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यसः। विश्वो विश्वभुगाराध्यो धर्मो धन्यः शुभाननः। भूतिदो भूतिकृद्भूतिः पितॄणां ये गणानव। कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यताहेतुरनगः षडिमे ते गणाः स्मृताः। वरो वरेण्ये वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा दाता सप्तैते च गणाः स्मृताः। महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तथैवैते पितॄणां पापनाशनाः। सुखदो धनदच्छान्यो धर्मदोऽन्यच्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम्। 31 पितृगणा एर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितम्। इति श्रीगरुडपुराणे ऊननवतितयोऽध्याये रुचिकृत पितृस्तोत्रम्।